प्रारंभं करिष्यामः। हेलो। श्रूयते? ओके ओके, ठीक है। अधुना प्रारभ्यते। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमसम्माननीयाः अस्य व्याख्यानमाला कार्यक्रमस्य अध्यक्षाः बनारस हिंदू विश्वविद्यालयस्य व्याकरण विभागस्य वरिष्ठाः आचार्याः रमाकान्त पाण्डे महोदयाः अस्य कार्यक्रमस्य संयोजकाः डॉक्टर राजकुमार महोदयाः उपस्थिताः तपस्विनः आचार्याः विद्वत्तल्लजाः विद्वांसः विदुष्यश्च शोधछात्राः व्याकरणशास्त्रजिज्ञासवः एतत् महत्भागधेयं वर्तते यत् संस्कृतशौर्यम् इति आमुखपटले मासव्यापी व्याख्यानकार्यक्रमः प्रचलति। एतत् अस्माकं सर्वेषां महत्सौभाग्यम् अस्ति, यतोहि कोरोनाकाले अस्माकं सम्मेलनं नैव भवति साक्षात्, अतएव ऑनलाइन माध्यमेन शास्त्ररक्षा भवति। एतत् अस्माकं महत्सौभाग्यं भवति। अपरमपि सौभाग्यं भवति यत् अस्माकं समेषां गुरूणां स्मृतिनिमित्तं इयं व्याख्यानमाला समायोजिता। भवन्तः जानन्ति एते गुरवः विभिन्नेषु शास्त्रेषु कृतभूरि परिश्रमाः महान्तः विद्वांसः छात्रवत्सलाः परमदयालवः आसन्। व्याकरणशास्त्रे एतेषां महत्पाण्डित्यम् आसीत्। अस्माभिः सर्वैः अनुभूतं। गंगायाः कूले उषित्वा तपः तप्त्वा
शास्त्राणि अधीतवन्तः एवञ्च छात्रान् आहूय गृहे उपविश्य पाठितवन्तः। तेषां महती शास्त्र परंपरा छात्र परंपरा विद्यते। भारतवर्षे सर्वत्र तेषां महोदयानां छात्राः विराजन्ते। ममापि सौभाग्यं यत् बहुवारं तैः महोदयैः साकं मम साक्षात्कारः जातः, मया सान्निध्यम् अपि प्राप्तं। तेभ्यः करकमलेभ्यः पुस्तकद्वयम् अपि मया अधिगतं। तत्र एकं पुस्तकं भवति भूषणसार परमलघुमञ्जसयोः सिद्धान्तविमर्शः, अपरः मन्ये मुक्तिवादः अथवा मुख्यवादः इति अपरं पुस्तकम्। अतएव मत्कृतेपि एतत् सौभाग्यं भवति तेषां महानुभावानां शिवसायुज्यानां गुरुवराणां स्मृति प्रसंगे परिभाषेन्दुशेखर विषये किमपि वच्मि। एतद् महत् सौभाग्यं मम। एवञ्च एतदर्थं मया कश्चन सुयोगः लब्धः। अतएव येन सुयोगः प्रदत्तः तेभ्यः कृतज्ञतां धन्यवादं च वितनोमि। भवतु नाम तत्र आलोच्य विषयः भवति भूतिटीकायाः पदार्थविमर्शः इति। भवन्तः जानन्ति यत् व्याकरणशास्त्रे परिभाषाशास्त्रस्य महत् उपयोगित्वं वर्तते। यद्यपि परिभाषासूत्राणि पाणिनिना प्रणीतानि सन्ति, किन्तु अष्टाध्याय्यां परिभाषाशब्दस्य प्रयोगः पाणिनिना न कुत्रापि कृतः, अथवा एतद् परिभाषासूत्रम् एतद् अधिकारसूत्रम् इति कुत्रापि नोक्तम्। किन्तु परवर्तिभिः व्याख्याकारैः यथा वार्तिककार भाष्यकार प्रभृतिभिः आचार्यैः परिभाषा सूत्र विषये चर्चा कृता। एवञ्च बहवः परिभाषाकाराः अपि सन्ति। ब्याडिः, तत्र शिरदेवः, पुरुषोत्तमदेवः, हेमाद्रिः, नागेशभट्टः एवं भूताः बहवः परिभाषाकाराः आसन्। तत्र तेषु परिभाषाकारेषु नागेशः मूर्धन्यतमः वर्तते। नागेशेन विरचितः परिभाषाग्रन्थः भवति परिभाषेन्दुशेखरः। अतएव भारतवर्षे सर्वत्र परिभाषेन्दुशेखरस्य पठनं पाठनं प्रचलति। अतएव अस्य ग्रन्थस्य उपरि बह्व्यः टीकाः अपि टीकाकारैः प्रणीताः। तेषु नागेशभट्टस्य यः साक्षात् शिष्यः वैद्यनाथपायकुण्डे महोदयाः आसन्, तेन तत्र गदा नाम्नी टीका विरचिता। एवञ्च भैरवमिश्रेण भैरवीटीका, तदनन्तरं तरङ्गिणी टीका, भास्करी टीका, चंद्रिका टीका, एवं तत्र वाक्यार्थचंद्रिका टीका। एवं प्रकारेण
बह्व्यः टीकाः विरचिताः। तेषु तात्याशास्त्रे प्रणीता भूतितिलकनाम्नी एका टीका वर्तते। अस्याः टीकायाः महत्त्वं वरिवर्ते, यतो हि बहुषु स्थलेषु तेन महोदयेन स्वकीयं मतं प्रदत्तम्, अन्येषां मतम् अपि खण्डितम्। अतः तेषां महत्त्वं वर्तते। एवं च अस्यां टीकायां शास्त्रार्थशैली अपि दरीदृश्यते। अतएव इयं टीका आयोजकैः विषयत्वेन चिताः। अतएव अस्मिन् विषये अस्माभिः विचारः करिष्यते। तत्र यद्यपि बह्व्यः परिभाषाः सन्ति, तेषु अर्थवत् ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषा अत्र आलोच्यत्वेन मया स्वीकृता। यतो हि अस्यां परिभाषायाम् उपरि तत्र भूतिटीकाकारेण किञ्चित् स्वकीयं मतं प्रस्तुतम्। एवं च स्वल्पसमयाभ्यन्तरे अस्याः परिभाषायाः व्याख्यानं सम्पन्नं भविष्यति इति मनसि निधाय यं परिभाषा मया अङ्गीकृता। भवतु नाम भवन्तः जानन्ति अर्थवत् ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषायाः भूतिटीकायाः पदार्थविमर्शः इति विषयं मुदरीकृत्य चर्चा करिष्यते। मया उक्तम् अष्टाध्याय्यां यद्यपि परिभाषा शब्दस्य प्रयोगः पाणिनिना न कृतः, तापि वार्तिककारेण अणुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य उपरि वर्णपाठः उपदेशः इति च ईश्वरकालात् इति वार्तिकं पठितं। पतञ्जलिना यद्यपि परिभाषायाः साक्षात् लक्षणं न कृतं, तथापि तस्य वर्णनात् प्रतीयते यत् परिभाषा सर्वशास्त्र उपकारिका प्रकाशिका च, येन प्रकाशेन सूत्रस्य अर्थः स्पष्टी भवति। अतएव तत्र परिभाषायाः स्वरूपविषये अपि विचारः वर्तते। परिभाषायाः बहूनि लक्षणानि शास्त्रकारैः टीकाकारैः प्रदत्तानि, तथापि अतीव सरलं लक्षणं भवति। अनियमे नियमकारिणी या सा परिभाषा इति। परिभाषायाः एतत् सरलं लक्षणं भवति। परिभाषापदमिदं शुद्धरूढपदम्, अतः संज्ञाशास्त्रादिषु अतिव्याप्तिः न भवति। एवं च तत्र परिभाषापदवत् प्रत्याहारपदवत् परिभाषापदम् अपि शिष्टव्यवहारविषयेषु योगरूढं परितः भाष्यते या सा परिभाषा। अतएव तत्र अन्यतपि लक्षणं कृतं लिंगवत्वे सति नियामकत्वं। नियामकत्वम् इत्यस्य अनियमे नियमकारिणीत्वम् इति अर्थः।
अनियमत्वं नाम न्यूनाधिकवृत्तित्वं। तत्र परिभाषा न्यूनाधिकलक्ष्यदेशे गन्तुं प्रवृत्तं विधिसूत्रं नियम्य यथादेशं यथालक्ष्यं वा प्रवर्तयति। अतएव उक्तम अनियमे नियमकारिणी परिभाषा इति। अत्रापि तत्र आदौ एव भूतिकारेण उक्तम यत् परिभाषाणाम् अनियमे नियमकारित्वात्। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः व्याख्यानावसरे आदौ एव भूतिकारेण उक्तं परिभाषाणाम् अनियमे नियमकारित्वात् इति। अत्र परिभाषायाः किम् अवतरणं भवति इति जिज्ञासा भवति। अवतरणं विहाय परिभाषायाः चर्चां कर्तुं न समर्थाः वयम्। अतएव अवतरणविषये चर्चा करिष्यते। यत् प्रपूर्वकात् वह धातोः अक्तप्रत्यये वचि स्वपि जजादीनां कितीत्यनेन जजादित्वात् संप्रसारणे व इत्यस्य स्थाने उकारे जाते संप्रसारणात् च इति पूर्वरूपे तदनन्तरं तत्र ऊहक्त इति जाते होडः इति सूत्रेण हकारस्य ढकारः विधीयते। ततः झसस्तथोर्धूधः इति सूत्रेण तप्रत्ययघटकस्य तकारस्य धकारः भवति। तदनन्तरं ष्टुत्वे प्र ऊढ ढ इति जाते ढोढे लोपः इति सूत्रेण ढकारस्य लोपः भवति। ततः ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रेण ऊकारस्य दीर्घे प्रादुः ढोढ्येषु इति वार्तिकेन गुणं बाधित्वा वृद्धिः विधीयते वा वृद्धौ प्रौढः इति रूपं निष्पन्नं भवति। एवं च प्रपूर्वकात् वह धातोः कवतु प्रत्यये पूर्ववत् निष्पन्ने प्रौढवान् इत्यत्रापि गुणं बाधित्वा वृद्धिः प्राप्नोति। परन्तु अत्र गुणविधानम् अस्माकम् इष्टं भवति। अतः वृद्धिवारणाय अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा स्वीक्रियते। एवं च प्रौढः इत्यत्र सार्थकः ऊढशब्दपरे वृद्धिः विधीयते। परन्तु प्रौढवान् इत्यत्र कवतु प्रत्ययान्तस्य एव अर्थवत्वम् अस्ति। तत् एकदेशस्य ऊढशब्दस्य निरर्थकत्वात् अनया वृद्धिः न भवति इति परिभाषायाः अवतरणं भवति। अतएव आदौ उक्तम् अस्ति ननु प्रौढवान् इत्यत्र प्रादुः डोढे इति वृद्धिः स्यात्। अत आह
अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति। तत्र तत् परिभाषायाः अर्थविषये चर्चा करिष्यते। अत्र परिभाषायां ग्रहणशब्दः वर्तते। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति। अत्र ग्रहणशब्दे कः प्रत्ययः स्यात् इति यदि विचारः करिष्यते तर्हि बाहुलकात् कर्तरि ल्युट् प्रत्ययो भवति। यदा कर्तरि ल्युट् प्रत्ययः स्वीक्रियते तदा ग्रहणशब्दस्य अर्थो भवति बोधकः। ततः षष्ठीसमासे अर्थवतः ग्रहणम् अर्थवत् ग्रहणम् इति सिद्ध्यति। अर्थवत् ग्रहणे इत्यत्र तदघटितशास्त्रे लक्षणा स्वीकरणीया भवति। तेन अर्थबोधकपदघटितशास्त्रे अनर्थकस्य ग्रहणं न भवति इति परिभाषार्थः फलितः भवति। यदि ग्रहणशब्दे भावे लुट् प्रत्ययो विधीयते तदा संभवति इति पदम् अध्याहृत्य परिभाषायाः अर्थः क्रियते चेत् तर्हि अर्थवत् ग्रहणे संभवति सति अनर्थकस्य ग्रहणं न भवति इति परिभाषार्थः फलति। अतएव एतद् एव अभिलक्ष्य वा भावे ल्युट् प्रत्ययम् अभिलक्ष्य भूतिकारे उक्तं संभवति इत्यस्य पूरणेन अर्थवत् ग्रहणे संभवति नानर्थकस्य इति तदर्थः। अतएव भूतिकारे उक्तम् अस्ति संभवति इत्यस्य पूरणेन अर्थवत् ग्रहणे संभवति नानर्थकस्य इति तदर्थः। एवंच संभवति इति पद अध्याहारस्य प्रयोजनमपि भूतिकारेण प्रदत्तम्। किमर्थं संभवति इति पदम् अध्याहृत्य एवं भूतः अर्थः क्रियते इति जिज्ञासायां भूतिकारेण उक्तं। संभव अत्र अत्वसन्तस्य इति सूत्रे अर्थवतः असंभवात् एव अनर्थकस्य अतोः ग्रहणं सिद्धम्। किमुक्तं पुनरपि उच्यते अत्वसन्तस्य इति सूत्रे अर्थवतः असंभवात् एव अनर्थकस्य अतोः ग्रहणं सिद्धम्। तस्य अयमेव आशयः भवति यत् अत्र सूत्रे नाम अत्वसन्तस्य च धातुः इति सूत्रे विद्यमानम् अतु इति पदं निरर्थकं वर्तते। मतूप् बतूप् इत्यादयः प्रत्ययाः अर्थवन्तः मतूप् बतूप् इत्यादयः प्रत्ययाः अर्थवन्तः सन्ति। तस्य एकदेशस्य अतु इत्यस्य अनर्थकत्वात् अत्वसन्तस्य इति सूत्रे अतुग्रहणं व्यर्थं स्यात्। अतः
अत्र परिभाषेयं न प्रवर्तते। अत्र अर्थवतः अतोः असंभवात् अनर्थकस्य अतोः ग्रहणं भवतीति भूतिकारस्य आशयः। तदनन्तरं तत्र उच्यते परिभाषेन्दुशेखरे विशिष्टरूपोपादने अस्याः प्रवृत्तिः भवति। यं परिभाषा अर्थ विशेष विशिष्ट शब्द स्वरूप उपादान स्थले एव प्रवर्तते। तादृश तद्वर्णोत्तर तद्वर्णात्मक आनुपूर्वी रूप विशिष्ट रूप उपपादने एव अर्थस्य विशेषणतया शब्दस्य च विशेष्यतया उपस्थितिः संभवति। तदुक्तं व्याख्याकारैः तदुक्तं भूतिकारैः विशिष्ट रूप उपादानत्वञ्च आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वेन इति उक्तम्। विशिष्ट रूप उपादाने अस्याः प्रवृत्तिः इति नागेशेन यदुक्तम् अत्र किं तावत् विशिष्ट रूप उपादानत्वं च इति जिज्ञासायां भूतिकारैः उक्तम् आनुपूर्व्यावच्छिन्न विषयता प्रयोजकत्व इत्यादि उक्त रूपम् इति। अर्थात तद्वर्णोत्तर तद्वर्ण रूप आनुपूर्वी ग्रहण इत्यर्थः। अर्थात वर्ण समूहे इत्यर्थः इति। एवं च अस्याः परिभाषायाः किं मूलम् इति विचारः मूले वर्तते। एवं च भूतिकारैः अपि विचारः कृतः। अत्र भवन्तः जानन्ति एवं भूतः कश्चिदपि प्रत्ययः नाम ज्ञानं नास्ति यत्र शब्दो न भासते। अमुमेव अर्थं वदति भर्तृहरिः नशोस्ते प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धम् इव ज्ञानं सर्वं शब्देन भासते। नशोस्ते प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धम् इव ज्ञानं सर्वं शब्देन भासते। शब्देन अर्थस्य इव शब्दस्य स्वस्वरूपात्मकस्यापि उपस्थितिः भवति। लोके शास्त्रे च यस्य कस्यापि शब्दस्य उच्चारणे शब्दस्य स्वरूपं तस्य अर्थश्च प्रतीयते। लोके शब्दे कार्यं न संभवति। अतः अर्थस्य प्राधान्यं शब्दस्य अप्राधान्यं वर्तते। यदि शास्त्रे अर्थस्य प्राधान्यं स्वीकरिष्यते तर्हि सर्वं शास्त्रीयकार्यं व्यर्थं स्यात्। यथा राजससुरात् यत् इत्यादौ राजादिपदात्
उपस्थितस्य मांसपिंडार्थक राजपदार्थस्य उत्पाद्यमानेन यत् प्रत्ययेन सह पौर्वापर्यं न सिद्ध्यति। एवं च अग्नेर्ढकित्यत्र अग्निरूपार्थात् परो ढकिति न संभवति। अतः व्याकरणशास्त्रगृहीतः अग्न्यादिशब्दः लोक असिद्ध अर्थम स्वीय आनुपूर्व्यं च बोधयति। अग्न्यादि शब्दः लोक प्रसिद्धम अर्थम स्वीय आनुपूर्व्यं च बोधयति। अत्र अर्थो न विशेष्यः। यदि अर्थः विशेष्यः स्यात् अग्नेर्ढक इति ढगादि शास्त्रीय विधेः बाधो भवति। सर्वथा त्यागे प्रमाणं नास्ति। अतः शब्दः विशेष्यतया अर्थस्तु विशेषणतया स्वीक्रियते। अतः शाब्दबोधे विशेष्यतया अन्वयात् अर्थ विशिष्टस्य एव शब्दस्य ग्रहणं भवति, न तु अनर्थकस्य शब्दस्य। अतः अर्थवत् ग्रहण परिभाषा सिद्धा भवति। तदुक्तं नागेशेन परिभाषेन्दुशेखरे विशिष्ट रूप उपादाने उपस्थितार्थस्य शब्दं प्रति विशेषणतया अन्वय संभवे त्यागे मानाभावः अस्याः मूलम् इति उक्तम्। अत्र पक्षे भूतिकारेण शंका उत्थापिता। उपस्थितस्य अर्थस्य शब्दं प्रति इति नागेशोक्तग्रन्थेन अस्याः परिभाषायाः युक्तिमूलकत्वं संसाधितम्। भाष्यकारेण स्वं रूपम् इति सूत्रं प्रत्याख्याय अस्याः युक्तिमूलकत्वं प्रतिपादितम्। तत्र लोकशक्त्या शब्देभ्यः अर्थमात्रस्य उपस्थितिः भवति। शब्दस्य अनुपस्थितौ तत्र विशेषतया अर्थस्य अन्वयो न संभवति। अतः विशेषणतया अन्वय संभवे त्यागे मानाभावः इति नागेशोक्तिः असंभवा स्यात्, असंगता स्यात् इति शंका उदेति। अत्र भूतिकारेण समाहितं पूर्वपक्षम् उत्थाप्य स्वकीयः सिद्धान्तः अपि प्रदत्तः। अत्र केचित् उक्त्वा पक्षद्वयं समुपस्थाय स्वकीयं मतम् उपन्यस्तं भूतिकारेण। तत्र प्रथमः पक्षः भवति शब्दानाम् अर्थविशिष्टे शब्दे शक्तिः घटम् उच्चारयति इति प्रयोगात् घटमानय इत्यादौ शब्दे आनयनकर्मतयाः बाधात् अर्थस्य लक्षणया बोधः इति वदन्ति इति तैः उक्तम्। अर्थात् अस्य तात्पर्यं भवति घटम् उच्चारय इत्यादौ कम्बुग्रीवादिमत् अर्थबोधकं घटशब्दम् उच्चारय इति बोध जायते। अतः
अर्थ विशिष्टे शब्दे शक्ति ही वर्तते। तेन घटमानय इत्यादौ घटशब्दवाच्यं कम्बुग्रीवादिमन्तम् आनय इति अर्थबोधः न भवति। एतत् अर्थबोधाय लक्षणा स्वीकर्तव्या भवति। तत्र द्वितीयः पक्षः भवति अर्थे शक्तिः पदानां शब्दे च लक्षणा तेन घटम् उच्चारयति इत्यत्र लक्षणया बोधः घटमानय इत्यादौ शक्त्या इति वदन्ति इति भूतिकारेण उक्तं। तस्य अयमेव आशयः भवति यत् अत्र पक्षे शक्त्या घटमानय इत्यादौ घटशब्दवाच्यं कम्बुग्रीवादिमन्तम् आनय इति बोध जायते। किन्तु घटम् उच्चारय इत्यत्र कम्बुग्रीवादिमत् अर्थबोधकं घटशब्दम् उच्चारय इति अर्थबोधनाय लक्षणा स्वीकरणीया। यतो हि घटपदार्थस्य उच्चारणं कदापि न संभवति। तैव संपूर्वक ही अर्थस्य संप्रत्ययः आतश्च सर्व शब्दपूर्वक इति स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रभाष्ये उक्तम्। अतः शब्दार्थयोः उभयोः अपि पदानां शक्तिः इति मनसि निधाय एतत् पक्षद्वयं समुपस्थापितं भूतिकारेण। तत्र शब्द विशिष्टे अर्थे अर्थ विशिष्टे शब्दे च शब्दानां शक्तिकल्पने शक्यतावच्छेदके गौरवं भवति। अतएव भूतिकारेण स्वकीयं मतम् अत्र प्रदत्तम्। अत्र मतद्वयेपि लक्षणानुसरणस्य आवश्यकत्वेन गौरवात् शब्दे अर्थे च खण्डशः शक्तिः पदानाम् इति तु वृद्धाः इति उक्तम्। अस्य कथनस्य अयमेव आशयः भवति यत् लाघवात् शब्दानां खण्डशः शक्तिः कल्प्यते। लोके आनयनादिकार्यं शब्दस्य कर्तुं न शक्यते। तेन व्यवहारस्य सिद्धिः न भवति। अतः अर्थस्य विशेषतया शब्दस्य विशेषणतया बोध भवति। शास्त्रे तु अग्नेर्ढक् इत्यादौ अग्निरूपात् अर्थात् ढक् प्रत्ययस्य विधानं न संभवति। एवं च प्रातिपदिकात् इति अधिकारः वर्तते। प्रातिपदिकात् इत्यनेन साकम् अपि अन्वयः न संभवति। प्रत्ययः कस्मात् भवति? परत्वम्। अतएव प्रत्ययपरकत्वमपि न सिद्ध्यति। अतः शब्दस्य विशेष्यतया अर्थस्य विशेषणतया च बोधः स्वीक्रियते इति भूतिकारकथनस्य आशयः भवति। तदुक्तं भूतिकारेण उक्तं तत्र अर्थस्य विशेष्यत्वम् औत्सर्गिकम्। तत् असंभवे तु शब्दस्य एव विशेष्यत्वात्। तथा च अग्नेर्ढक् इत्यादौ ढकि
अग्निरूपार्थात् परत्वस्य बाधेन तत्र अग्निशब्दस्य विशेषत्वम् उपस्थितार्थस्य अग्निरूपार्थस्य अग्निशब्दं प्रति विशेषणतया अन्वय संभवे तत्यागे मानाभावः। अग्नेर्ढकित्यस्य अग्निरूपार्थवाचक अग्नि शब्दात् ढकित्यर्थः। तथा च तत्र अर्थविशिष्टस्य एव शब्दस्य ग्रहणम् इति एवं युक्तिमूलिका परिभाषा इति भावः। प्रादुः इत्यत्रापि एवमेव इति भूतिकारेण उक्तम् अस्ति। अस्य अयमेव आशयः भवति यत् अग्नेर्ढक् सूत्रे अग्निशब्दे विशिष्टरूपस्य उपादानं भवति। अतः अर्थविशिष्टात् अग्निप्रातिपदिकात् ढक् प्रत्ययं विधाय अग्निर्ढक् इति सूत्रं चरितार्थं भवति। अतः निरर्थकस्य अग्निशब्दस्य ग्रहणं किमर्थम् इति प्रश्नः आगच्छति। एतेन एतत् सिद्धं भवति यत् शास्त्रे यदि सार्थकशब्दः प्राप्यते तदा शास्त्रे उच्चरितस्य सार्थकशब्दस्य एव ग्रहणं भवति, न तु निरर्थकस्य। एवं च प्रौढः इत्यत्र प्रऊढः इति दशायां सार्थके ऊढशब्दपरे वृद्धिविधानाय वार्तिकं चरितार्थम्। अतः प्रऊढवान् इत्यत्र निरर्थके ऊढशब्दपरे वृद्धिः न प्रवर्तते। अत्र भूतिकारस्य एका शंका वर्तते। विशिष्टे शक्ति अंगीकारे शाब्दबोध प्रकारतया भासमाने शब्दे अर्थे वा पदार्थान्तरस्य अन्वयः स्यात् इति शंका उदेति। यतो हि मुख्य विशेष्यता शब्दे अर्थे च उभयत्र विद्यते। घटमानयति इत्यत्र घटपदेन कदाचित् शब्दस्यापि विशेषरूपेण बोधः स्यात्। एवं च घटम् उच्चारय इत्यत्र कदाचित् अर्थस्यापि विशेषरूपेण बोधः स्यात्। अतः अत्र अर्थे पदार्थान्तरान्वयापत्तिः स्यात् इति भूतिकारेण शंका समुपस्थापिता। एवं च तेन समाहितं यत् वस्तुतः अत्र न कश्चन दोषः वर्तते। अत्र इतरपदार्थनिष्ठ प्रकारता निरूपित विशेष्यताक शब्दबोधं प्रति तत्पद प्रयोज्य शाब्दबोधीय विशेषता निरूपित प्रकारताश्रयत्व प्रकार तात्पर्य विशेष्यत्व अभाव समानाधिकरण विशेष्यत्व अवगाहि ज्ञानं कारणम् इति स्वीक्रियते। अतएव भूतिकारेण उक्तं यत् घटमानयति इत्यत्र घटपदार्थे तत् घट शब्द प्रयोज्य शाब्दबोधीय विशेष्यता निरूपित प्रकारताश्रयत्व प्रकारतात्पर्य विशेषत्वाभावेन तत्समानाधिकरण विषयत्व अवगाहि ज्ञानस्य सत्त्वेन तत्र पदार्थान्तरान्वये
न कोऽपि बाधकः। अत्र पुनरपि भूतिकारस्य शंका वर्तते। ऊढशब्दः वहनकर्मरूपार्थेन अर्थवान् भवति। अतः ऊढशब्देन उपस्थितस्य वहनकर्मरूपस्य अर्थस्य केन सम्बन्धेन अन्वयो भवति इति भूतिकारेण प्रश्नः उत्थापितः। भूतिकारस्य समाधानम् एवं भवति। स्वविषयक बोधजनकत्व प्रकार तात्पर्य विशेष्यत्वरूप संबंधेन पदे अर्थस्य अन्वय स्वीकारे न दोषः। अत्र जनकता च स्वरूपयोग्यता रूपा एव बुद्ध्यम्। तत्र यदि वाचकत्वरूप संबंधेन अत्र अन्वयः न संभवति, एवं च बोधजनकतावच्छेदक आनुपूर्वी इत्यपि न भवति इति मनसि निधाय तत्र शंका कृता। एवं च तत्र समाधानं दत्तम्। तदनन्तरं विचारः प्रचलति। कल्पितः शास्त्रोऽपि अर्थः गृह्यते। अत्र अर्थवत् पदेन न केवलं लौकिको अर्थः गृह्यते, अपितु शास्त्रीयः अर्थः अपि गृह्यते। अतएव उच्यते लोके प्रौढ़ इति समुदायस्य एव अर्थवाचकत्वं स्वीक्रियते। प्रौढ़ पदघटक ऊढ़ शब्दस्य अर्थवत्वं नास्ति लोके, परन्तु शास्त्र प्रक्रियायाः निर्वाहाय शास्त्र प्रामाण्येन शास्त्रीयस्यापि कल्पितस्य प्रकृत्यर्थस्य च ग्रहणात् ऊढ़ शब्दः वहनकर्म रूपार्थेन अर्थवान् भवति। यतोहि बहुधातोः कर्मणि अर्थे प्रत्यय भवति। अतएव वहनकर्म रूपः अर्थः वर्तते। अत्र कल्पिताभ्याम् अन्वय व्यतिरेकाभ्याम् एतत् सिद्ध्यति। अस्य अयमेव आशयो यत् लोके सुबन्तसत्त्वे अर्थप्रतीतिः सुबन्ताभावे च तद् अप्रतीतिः इति अन्वय व्यतिरेकौ सुबन्त एव गृहीतौ स्तः। नैयायिकानां मते तु भवन्तः जानन्ति अन्वयः व्यतिरेकः तत्सत्त्वे तत्सत्ता तदभावे तदभावः इति। नैयायिकानां मते तु आबाप उद्बापाभ्यां प्रातिपदिकेपि अन्वय व्यतिरेकौ स्तः। अर्थात् घटमानय इत्युक्तौ घटमिति पदस्य घटत्वावच्छिन्न घटत् कर्मरूपत्वरूप अर्थः इति बोधः भवति। तत्र घटमानय इत्युक्ते घटमिति पदस्य घटत्वावच्छिन्न घटकर्मत्वरूपः अर्थः इति बोधः जायते। ततः घटेन जलमानय इत्युक्तौ घटपदं घटत्वावच्छिन्ने सक्तम् अमिति कर्मत्वरूपे अर्थे सक्तम् इति प्रतीयते। अतः आबाप उदुपापाभ्यां प्रातिपदिके अन्वय व्यतिरेकौ कल्पयित्वा तस्य ताभ्याम् अर्थवत्वं कल्प्यते। अत्र ऊढवान् इत्यत्र तु शास्त्रीयोऽपि अर्थः कवतु प्रत्ययान्ते वर्तते, न तु तद एकदेशे ऊढ इत्यत्र। अतः
अत्र न वृद्धि भवति। अत्र विषये भूतिकारस्य एवं विचारः वर्तते, कल्पितौ च अन्वय व्यतिरेकौ च ताभ्यां कल्पित इति विग्रहः, तथा च तादृश तात्पर्य विषयत्वस्य ऊढादि शब्दे कल्पनया सूत्रचारितार्थ्यम् इति भावः। यत्र तु तदतिरिक्तार्थस्य अभावेन अन्वय व्यतिरेक कल्पनयाः अपि असंभवः, तत्र शास्त्र प्रक्रिया निर्वाहाय कल्पितोऽपि अर्थः एतत् परिभाषायां विद्यते इति तेन उक्तं। यथा यावकः बालकः इत्यादौ किं भवति न, बालकशब्दस्य यः अर्थः, बालशब्दस्य सोऽपि अर्थः, यावशब्दस्य यो अर्थः यावकशब्दस्यापि स एव अर्थः। अत्र यावक इत्यादौ क प्रत्यये कृते अकृतेपि समानार्थः अवगम्यते। अतएव अत्र किं क्रियते, प्रतीयते येन प्रत्ययः इति महासंज्ञया क प्रत्ययस्य प्रकृत्यर्थेन अर्थवत्वं स्वीक्रियते शास्त्रीय विधि संपादनाय। अत्र विषये शास्त्र कल्पितस्यापि अर्थस्य ग्रहणे भाष्य प्रमाणं वर्तते। अत्र संख्यायाः अतिसदन्तायाः कन् इति सूत्रस्थं भाष्यं प्रमाणम् अस्ति। कतिभिः कृतं कतिकम् इत्यत्र संख्यायाः इति सूत्रेण कन् प्रत्ययोः न प्राप्नोति इति शंका। यतो हि कति शब्दस्य अन्ते तिः वर्तते, अर्थवतः तेः ग्रहणं भवति इति भाष्यकारेण उक्तम्। अत्र किं भवति, यथा विंशतेः तिः अर्थवान् भवति, किन्तु कति इत्यत्र डति प्रत्ययो भवति, अतः डतेः तिः निरर्थकः। प्रत्ययसहित प्रकृतितः अर्थबोध भवति, केवलस्य प्रत्ययस्य प्रकृतेः वा अर्थबोध न भवति। अतः विंशतेः तिः अपि निरर्थकः इति पुनरपि शंका कृता। तेन तेः पर्युदाथः कथं सम्भवति, संख्यायाः अतिसदन्तायाः कन् इत्यत्र तेः पर्युदासः कथं सम्भवति, अत्र सर्वः तिः अनर्थकः निरर्थकः। अतः भाष्यकारेण उक्तम् अन्वयव्यतिरेकाभ्यां ज्ञायते यत् केवल प्रत्ययोऽपि अर्थवान्। शास्त्र व्यवस्था हेतु अन्वय व्यतिरेक अर्थवत्ता आश्रियते इति कयटेनापि प्रतिपादितम्। तदनन्तरं विचारः प्रचलति वर्णग्रहणेषु अस्याः परिभाषायाः प्रवृत्तिः न भवति इति। इयं वर्णग्रहणे नाम वर्णबोधकपदे न प्रवर्तते इत्याशयः। विशिष्ट रूप उपादाने एव प्रवर्तते। विशिष्ट रूप उपादान स्थले एव अर्थस्य विशेषणतया शब्दस्य च विशेष्यतया उपस्थितिः
संभवति। अतः वर्णग्रहणे अल्ग्रहणे च नेयं प्रवर्तते इति उक्तम्। अत्र विषये भूतिकारस्य स्पष्टीकरणं वर्तते। अकारादि वर्णानाम् अर्थरहिते शुद्ध तत्तद्वर्णादौ शक्तिः एका। वासुदेवादिरूपे अर्थे अवर्णादौ च खण्डशः शक्ति द्वितीया। तथा च अतइञ इत्यादौ वासुदेव रूपे अर्थे उपस्थिते य प्रत्यय परत्व अवधित्वस्य बाधे अपि अपरशक्त्या शुद्धवर्ण रूपार्थ उपस्थिते तदा अवधित्वस्य अभावेन तत्र औत्सर्गस्य अर्थविशेष्यत्वस्य च त्यागे प्रमाणाभावः इति तैः उक्तम्। अर्थात वर्णमात्रे शक्तिस्वीकारार्थ अर्थस्य उपस्थितिः न भवति, किन्तु यथा सार्थकवर्णः गृह्यते तथैव अनर्थकवर्णोऽपि गृह्यते। वर्णबोधकपदेन अनर्थकस्य वर्णस्य व्यावृत्तिः न भवति। यथा अतइञ इति सूत्रस्य अतः इति पदम् अकारवर्णस्य बोधकं भवति। अतः पदेन वासुदेवार्थवाचकम् अकारं स्वीकृत्य अस्य अपत्यम् इति विग्रहे यः प्रत्ययो विधीयते। इत्थं दक्षशब्दे समुदायस्य अर्थवत्वात् प्रत्येकवर्णः अनर्थकः। तथापि च्योकारोत्तरवर्तिनः अकारस्य अतइञ इति सूत्रे अतः पदेन ग्रहणं भवति। एवंच तत्र इयं प्रत्यये सति दाक्षी इति प्रयोगः सिद्ध्यति। वर्णग्रहणे अस्याः प्रवृत्ति अभावस्य फलं भवति यत् गणेशः इत्यादौ आद्गुणः इत्यनेन गुणसिद्धिः। अत्र समयाभावात् विशेषः नालोच्यते विशेषरूपेण। अत्र प्रसंगे किं भाष्यप्रमाणम् इति जिज्ञासायां नागेशः कथयति। लस्य सूत्रे भाष्ये अर्थवत् ग्रहणात् सिद्धम् इति चेत् न वर्णग्रहणेषु इति वार्तिकं पठितम्। अनेन ज्ञायते यत् वर्णग्रहणे अर्थवत् परिभाषा न प्रवर्तते। तत्र लुनाति इत्यत्र लादेशमाशंक्य अर्थवत् परिभाषया तत् समाधाय वर्णग्रहणात् अर्थवत् परिभाषायाः प्रवृत्तिः न स्यात् इति स्पष्टम् उक्तम्। एवंच यन विधिः तदन्तस्य इति सूत्रे भाष्ये अलैव अनर्थकेन तदन्तविधिः नान्येन अनर्थकेन इति वक्तव्यम् इति उक्तम्। अर्थात् अनर्थकात् अलः एव तदन्तविधिः भवति। अस्य तात्पर्यं यत् अतइञ सूत्रे अत इति वर्णग्रहणं भवति। अतः अत्र वर्णग्रहणे इयं परिभाषा न प्रवर्तते। अतः सार्थकस्य अनर्थकस्य च उभयप्रकारस्य अकारस्य ग्रहणं भवति। उभयोः अकारयोः ग्रहणात् अतइञ इत्यत्र येन विधि सूत्रेण तदन्तविधिः स्यात्। अस्य कथनस्य मूलकारणं भवति यत् इयं परिभाषा वर्णग्रहणे न प्रवर्तते। तेन वर्णग्रहणे अल्ग्रहणे वा इयं न प्रवर्तते इति सिद्धं भवति। अतएव एषा विशिष्टरूप उपादान विषये वृद्धाः इति मूले प्रतिपादितम्। अत्र
वृद्धाः इत्यस्य तात्पर्यं भवति भट्टोजिदीक्षिताः इति। तत्र भूतिकारेण अपि वृद्धाः इति उक्तं। वृद्धाः नाम भट्टोजिदीक्षिताः। यतोहि ओतिति सूत्रे शब्दकौस्तुभे दीक्षितेन उक्तं यत् यं च विशिष्ट रूप उपादाने एव प्रवर्तते इति। अत्र सूत्रसम्मतापि इयं परिभाषा इति उक्तम् अस्ति। अस्याः युक्तिमूलकत्वं प्रतिपाद्य सूत्रसम्मतत्वं प्रदर्शितं नागेशेन। तथा च स्वं रूपम् इति सूत्रे स्वशब्दः आत्मीयवाचकः तेन च अर्थो गृह्यते। रूपशब्देन स्वरूपं गृह्यते, अर्थात् शब्दस्वरूपं गृह्यते। अत्र अर्थः न विशेष्यः किन्तु शब्दविशेषणं नाम शब्दस्य विशेषणं। यतोहि ढकादिशास्त्रीयविधिः अर्थे न सम्भवति। एवं च अर्थविशिष्टः शब्दः संज्ञे शब्दशास्त्रीय संज्ञां विना इति सूत्राक्षरफलितत्वात् सूत्ररूपा एव एषा परिभाषा इति तत्र उक्तम् अस्ति। तत्र युक्तिसिद्धत्वपक्षे दोषः प्रदर्श्यते। भूतिटीकायां विचारः वर्तते। मन्ये पञ्चवादनं यावत् 10 निमेषाः तत्र समाप्तिं गमिष्यति। गोशब्दस्य बहवो अर्थाः सन्ति। गोशब्देन पशु, पृथ्वी, किरण एवं इन्द्रियादयो अर्थाः बुध्यन्ते। अर्थविशिष्टात् गोशब्दात् परं सर्वनामस्थानं णित्वत् स्यात् इति अर्थः स्वीकरिष्यते। तदा अत्र कीदृशः गोशब्दार्थो विवक्षितः इति प्रश्नः उदेति। यदि पशुरूपगोशब्दार्थो विवक्षितः तदा पृथ्वी वर्तते इति तात्पर्ये गौर्वर्तते इति प्रयोगे गोतोणित् इति सूत्रस्य प्रवृत्तिः न भविष्यति। यतोहि गोतोणित् इत्यत्र गोशब्देन अनेकेषाम् अर्थानाम् उपस्थितौ सकृत् उच्चरितः शब्दः सकृतेव अर्थं गमयति इति न्यायेन सर्वाधिकप्रसिद्ध्या सात्स्नालाङ्गुलककुद् इत्यादि अर्थवाचके गोशब्दे सूत्रस्य प्रवृत्त्या सूत्रं चरितार्थं भवति। एवं किरणः आपतति इति अर्थे गौरापतति इति न भविष्यति। अतः गोतोणित् इति सूत्रस्य आवृत्तिः करणीयाः। अतः सूत्रस्य तन्त्रावृत्त्याश्रयणे गौरवं भवति। अस्याः युक्तिसिद्धत्वं भाष्यकारेण स्वीकृतम्। एवं च स्वं रूपम् इति सूत्रं तेन प्रत्याख्यातम्। भूतिकारेण परेतु इति उक्त्वा अस्याः परिभाषायाः सूत्ररूपत्वमेव युक्तं न तु युक्तिसिद्धत्वम् इति कथितम्। अस्याः पङ्क्तेः आशयः मया उपस्थापितः। अत्र भूतिकारस्य स्वकीयं मतं विचार्यते। गोतोणित् इत्यादौ गोशब्देन अनेकार्थानाम् उपस्थितौ अपि सकृत् उच्चरितन्यायेन गोशब्देन एकस्य एव अर्थस्य अन्वयात् तद्वाचक गोशब्दे एव गोतोणित् इत्यस्य प्रवृत्त्या अपरार्थवाचक गोशब्दे तु प्रवृत्त्यर्थम् आवृत्तिः कल्पनीया स्यात् इति उपस्थाप्य ततः मम तु इति उक्त्वा स्वकीयं मतं प्रस्तौति भूतिकारः। सः कथयति गोशब्दस्य स्व आत्मीयार्थ विशिष्ट गोशब्दत्वावच्छिन्ने एकस्याः एव शक्तेः
स्वं रूपम् इत्यनेन बो बोधनात् जातिपक्षे आवृत्तिम अंतरैव सिद्धि। अर्थात जातिपक्षं समाश्रित्य भूतिकारेण एतत् समाहितम्। आत्मीयत्वेन सामान्यतः अर्थ उपस्थापक स्वपद उपादानेन जावत अर्थस्य संगित्वबोधनात् सकृत उच्चरित न्यायस्य विरोधः न भवति। अत्र पक्षेपि आवृत्तिः नावश्यकी, अतः न किमपि गौरवम्। सूत्रकारस्य मते कालिक संबंधेन अर्थ विशिष्टे शब्दे शक्तिः नास्ति, यतो हि शब्दस्य स एव अर्थः आत्मीयत्वेन स्वीक्रियते यदर्थ विषयक तात्पर्येण सह शब्दः उच्चार्यते। अतः तेनैव संबंधेन आत्मीयार्थ विशिष्टे शक्तिः भवति। एवं च जैन्यश्च इत्यादौ अपि बोध्यम् इति तेन उक्तम्। अर्थात् प्रत्ययानां प्रकृति समविव्याहारे एव अर्थस्य उपस्थित्या जैन्योश्च इत्यादौ भाष्यमते अर्थानुपस्थितिरेव स्यात्। सूत्रमते तु तत्रापि अपूर्व बोधनेन तेनैव अर्थस्य उपस्थित्या न दोषः इति तस्य आशयः। एवं प्रकारेण अर्थवत् ग्रहणे नानर्थकस्य ग्रहणं परिभाषा तत्र भूतिकारेः विवेचिता। तत्र नागेश भट्टस्य मतं सम्यक्तया तेन व्याख्यातं। मध्ये मध्ये स्वकीयम् अपि मतं प्रदत्तं। स्वल्पीयसा कालेन यत् किमपि साध्यं मंदबुद्ध्या मया तदेव उपस्थापितं। तत्र अधिकं भवद्भिः एव विचार्य तत्र ज्ञातव्यम्। अन्ते सर्वेभ्यः विद्वद्भ्यः पाण्डेमहोदयेभ्यः राजकुमारमहोदयेभ्यः कृतज्ञतां विनिवेद्य विरमामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवाद।